नमः संस्कृताय। संस्कृत साहित्य के अधीतियों, मैं संस्कृताश्रिता सूरजभान प्रयागराज से आज हम इस वीडियो में उत्तर रामचरित के मंगलाचरण व भरतवाक्य तत्पश्चात संपूर्ण तृतीय अंक का वाचन करेंगे। चैनल को सब्सक्राइब करें और लाइक करना न भूलें। बेल आइकन का बटन दबाना न भूलें। उत्तर रामचरित का मंगलाचरण। इदं कविभ्यः पूर्वेभ्यो नमो वाकं प्रशास्महे। विन्देम देवता वाचम् अमृतात्मात्मनः कलाम्। उत्तर रामचरित का भरतवाक्य। पापं भ्यश्च पुनाति वर्धयति च श्रेयांसि सेयं कथा। मंगल्या च मनोहरा च जगतो मातेव गंगेव च। तामेतां परिभावयन्त विनयै विन्यस्तरूपाम्बुधा। शब्दा ब्रह्मविदः कवि परिणतां प्राज्ञस्य वाणीमिमाम्। अब तृतीय अंक का वाचन करेंगे प्रथम श्लोक से। अनिर्भिन्नो गंभीरत्वात् अंतर्गूढ़घनव्यथः। पुटपाक प्रतीकाशो रामस्य करुणो रसः। रामस्य करुणो रसः। विचिवातै सीकरक्षोदशीर्तै आकर्षाद्भिः पद्मकिञ्जल्कगन्धान्। मोहे मोहे रामभद्रस्य जीवम् स्वैरं स्वैरं प्रेरितैस्तर्पयेति। ईदृशानां विपाकोऽपि जायते परमाद्भुतः। यत्रोपकरणी भावम् आयातिवं विधो जनः। परिपाण्डुदुर्बलकपोलसुन्दरं दधति विलोलकवरीकमाननं। करुणास्य मूर्ति अथवा शरीरिणी विरहाव्यथेव वनमेति जानकी। किसलयमिव मुग्धं बन्धनाद्विप्रलूनं। हृदयकमलशोषी दारुणो दीर्घशोकः। ग्लपयति परिपाण्डु चाममस्य शरीरं। सरदिजैव घर्मः केतकी गर्भपात्रम्। सीतादिव्या स्वकरकलितैः सल्लकी पल्लवाग्रे। अग्रे लोलः करिकलभको यः पुरा वर्धितो भूत्। वध्वा सार्धं पायसि विहरन् सोऽयमन्येन दर्पात्। उद्दामेन द्विरदपतिना सन्निपत्याभियुक्तः। अपरिस्फुटने क्वाणे कुतस्तीपि त्वमीदृशी। अस्तन्नित्नो मयूरिव चकितोत्कण्ठितं स्थिता। यत्र द्रुमायपि मृगा अपि बन्धवो मे यानि प्रिया सहचरः
चिरमध्यवासम् एतानि तानि बहुकन्दरनिर्झराणि गोदावरी परिसरस्य गिरिष्टटानि अन्तरलीनस्य दुःखाग्ने उद्दामं ज्वलिष्यतः उत्पीडैव धूमस्य मोहः प्रागावृणोति माम् त्वमेव ननु कल्याणी सञ्जीवय जगत्पतिं त्रिस्पर्शो हि पाणिस्ते तत्रैष निरतो जनः आश्चोतनं नु हरिचन्दनपल्लवानां निष्पीडितेन्दुकरकन्दलजोनुषेकः आतप्तजीविति पुनः परितर्पणोऽयं सञ्जीवनौषधिरशो हृदनुप्रशक्तः स्पर्शः पुरा परिचितो नियतं स एव सञ्जीवनस्य मनसः परितोषणस्य सन्तापजां सपदि यः परहृत्यमूर्छाम् आनन्दनेन जडतां पुनरातनोति आनन्दनेन जडतां पुनरातनोति तटस्थं नैरास्यात् अपि च कलुषं विप्रियवसात् वियोगे दीर्घेऽस्मिन् झटिते घटनास्तम्भितमिव प्रसन्नं सौजन्यात् दयितकरुणैगाढकरुणं द्रवीभूतं प्रेम्णा तव हृदयमस्मिन् क्षणैव प्रसादिव मूर्तस्ते स्पर्शस्नेहार्धशीतलः अद्यापि आनन्दयति मां त्वं पुनः क्वासि नन्दिनी ईनोद्गच्छत् विषकिशलया स्निग्धदन्ताङ्कुरेण व्याकृष्ट अस्ति सुतानुलवली पल्लवाः कर्णमूलात् सोऽयं पुत्रः तव मदमुचां वारणानां विजेता यत्कल्याणं वयसि तरुणे भाजनं तस्य जातः लीलोत्खातमृणालकाण्डकवल छेदेषु सम्पादिता पुष्करवासितस्य पयसो गण्डूषसंक्रान्तयः सेकः सीकरिणाकरेण विहितः कामं विरामे पुनः यस्नेहादनरालनालनलनी पत्रार्थपत्रं धृतम् अन्तःकरणतत्त्वस्य दम्पत्यो स्नेहसंश्रयात् आनन्दग्रन्थिरीको यमपत्यमिति पठ्यति अनुदिवससमवर्धयात् प्रियाति यमचिरनिरगतमुग्धलोलबरहं मणिमुकुट इवो छिका कदम्बे
नदतिशये स्वधुसखा शिखण्डी भ्रमिषु कृतपुटान्त मण्डलावृत्ति चाक्षु प्रचलितचटुलभ्रूटाण्डवैर्मण्डयन्त्या करकिशलयतालै मुग्धया नर्त्यमानं सुतमिव मनसा त्वां वत्सलेन स्मरामि कतिपयकुसुमोद्गमः कदम्बः प्रियतमया परिवर्धितोऽयमासीत् स्मरति गिरिमयूर एष दिव्या स्वजन इवात्रयतः प्रमोदमेति निरन्धबालकदली वनमाध्यवर्ती कान्तासखस्य शयनीयशिलातलन्ते अत्र स्थिता तृणमदाद्वनगोचरेभ्यः सीता ततो हरिणकैर्न विमोचते स्म नवकुवलय स्निग्धैरङ्गै ददन्नयनोशवं सततमपि नः स्वेच्छादृश्यो नवो नव एव श विकलकर्णः पाण्डोक्षायः शुचापरिदुर्बलः कथमपि स इत्युनेतव्यस्तथापि दृशो प्रियः विलुलितमतिपूरै बाष्पमानन्दशोक प्रभवमयवसृजन्ति पक्ष्मलोत्तानदीर्घा स्नपयति हृदयेशं स्नेहनिस्यन्दिनीते धवलमधुरमुग्धा दुग्धकुलेव दृष्टिः ददतु तरवः पुष्पैः अर्घ्यं फलैश्च मधुस्यूतः स्फुटितकमलामोद प्राया प्रवान्तु वनानिला कलं विरलं रज्यत् कण्ठा क्वडन्तु शकुन्तयः पुनरिदमयं देवो राम स्वयं वनमागतः करकमलवितीर्णैः अम्बुनिवारसस्पै तरुशकुनिकुरङ्गान् मैथिलीयान् पुष्यत् भवति मम विकारः तेषु दृष्टेषु कोऽपि द्रवैव हृदयस्य प्रसवोद्भेदयोग्यः त्वं जीवितं त्वमसि मे हृदयं द्वितीयं त्वं कौमुदी नयनयोरमृतं त्वमङ्गे इत्यादिभिः प्रियसतैः अनुरोध्य मुग्धां तामेव शान्तमथवा किमतः परीड। वासंती यही मूर्छित होती है इसी श्लोक के बाद। अयि कठोरयसः किलति प्रियं
किम यशो ननु घोरमतः परम् किमभवाद्विपिने हरणीदृशा कथय नाथ कथं बत मन्यसे त्रस्तैकहायनकुरङ्गविलोलदृष्टि तस्या परिस्फुरितगर्भभरालशाया जोष्णामयीव मृदुबालमृणालकल्पा क्रव्याद्भिरङ्गलतिका नियतं विलुप्ता पुरोत्पीडे तटाकस्य परिवाह प्रतिक्रिया शोकक्षोभे च हृदयं प्रलापैरिव धार्यते इदं विश्वं पाल्यां विधिवदभियोक्तेन मनसा प्रिया शोको जीवां कुसुममिव घर्मोग्लपयति स्वयं कृत्वा त्यागं विलपन विनोदोऽप्यसुलभस्तदद्यापोच्छ्वासो भवति ननु लाभो हि रुदितम् दलति हृदयं शोको वेगात् द्विधा तु न भिद्यते द्विधा तु न भिद्यते वहति विकलः कायो मोहं न मुञ्चति चेतनां न मुञ्चति चेतनां ज्वलयति तनुम् अन्तर्दाह करोति न भस्मसात् करोति न भस्मसात् प्रहरति विधि मर्मच्छेदी न क्रीन्तति जीवितं न क्रीन्तति जीवितं न किल भवतां दिव्यास्थानं गृहीभिमतं ततः गृहीभिमतं ततः तृणमिव वने शून्ये त्यक्ता न चाप्यनुशोचिता न चाप्यनुशोचिता चिरपरिचिता स्थितिभावास्तथा द्रवयन्ति मां तथा द्रवयन्ति माम् इदं शरणै अद्यस्माभिः प्रसीदतरुद्यते प्रसीदतरुद्यते दिव्याशून्यस्य जगतो द्वादशः परिवत्सरः प्रनष्टमिव नामापि न च रामो न जीवति नैता प्रियतमा वाचः स्नेहार्दा शोकदारुणा एतास्तामधुनो धारा स्योतन्ति सविषयास्त्वयि यथा तिरश्चीनमलातसल्यं प्रत्युप्तमन्तः सविषयश्चदन्तः तथैव तीव्रो हृदशोकसङ्को मरमाणे कृन्तन्नपि किं न षोढ वेलोलोला क्षुभितकरुणो
जिह्वडस्तम्भनार्थं यो यो यत्नः कथमपि समाधीयते तं तमन्तः भेत्वा प्रसरति बलात् कोऽपि चेतो विकारः तोयसेवा प्रतिहतरया शैकतं सेतुमोघः अस्मिन्नेव लतागृहे त्वमभवत् तन्मार्गदतीक्षणः साहंसैकृतकौतुकाचिरमभूत् गोदावरी सैकती आयान्त्यापर्यदुर्मनायितमिव त्वां वीक्ष्य बाधस्तया कातर्यादरविन्दकोर्मलनिभो मुग्धः प्रणामाञ्जलिः हा हा देवी स्फुटति हृदयं ध्वंसते देहबन्धः शून्यं मन्ये जगद्विरल ज्वालमन्तर्ज्वलामि सीदन्नन्धे तमसि विदुरो मज्जतीवान्तरात्मा विश्वं मोह स्थगयति कथं मन्दभाग्यः करोमि आलिम्पनमृतमयैरिव प्रलेपै अन्तर्वा बहिरपि वा शरीरधातुं संस्पर्शः पुनरपि जीवयत कस्मात् आनन्दात् अपरम् इव दधाति मोहम् गृहीतो यः पूर्वं परिणय विधौ कङ्कणधरः सुधासु तीपादै अमृतशिशिरैर्यः परिचितः स एवायं तस्यास्तदितकरौपम्यसुभगो मया लब्धः पाणी ललितलवलीकन्दलनिभः करपल्लवसतस्य सहसैव जडो जडात् परिभ्रष्टः परिकम्पिनः प्रकम्पी करान् मम स्वीद्यतः स्वीद्यन् सस्वीदरोमाञ्चितकम्पिताङ्गी जाता प्रिस्पर्शसुखी नवसा मरोन्नवाम्बा परिधूतसिक्ता कदम्बयष्टि स्फुटकोरकीव पौलातस्य जटायुषा विघटिता कार्ष्णाय सोऽयं रथः ते चैते पुरतः पिशाच वदना कंकालशेषाखरा खङ्गच्छिन्नजटायुपाक्षतिरितः सीतां चलन्ति वहन् अन्तर्व्यापृतविद्युदम्बुध इव द्याम्यभ्युदस्थादरी
उपायानां भावात् अविरत विनोदव्यतिकरै विमर्दैर्वीराणां जगति जनितात् अद्भुतरशः वियोगो मुग्धाक्षा स खलु रिपुघातावधिरभूत् कटोस्तोष्णीं सहयो निरवधिरयं तु प्रविलयः व्यर्थं यत्र कपीन्द्रशक्यमपि मे वीर्यं हरिणां वृथा प्रज्ञा जाम्बवतो न यत्र न गति पुत्रस्य वायोरपि मार्गं यत्र न विश्वकर्मतनयः कर्तुं न लोपि क्षमः सौमित्रेरपि पत्रीणाम विषये तत्र प्रिये क्वासि मे प्रत्युक्तस्यैव दैते तेष्णादीर्घस्य चक्षुषः मर्मच्छेदोपमैर्यत्नै सन्निकर्षो निरोध्यते एको रसः करुण एव निमित्तभेदात् भिन्नः पृथक् पृथगैव श्रयते विवर्तान् अवर्तबुद्बुदतरङ्गमयान् विकारान् अम्भो यथा सलिलमेव इतः समस्तम् अवनिर्मरसिन्धु सार्धमस्माद्विधाभिः स च कुलपतिराद्यश्छन्दसाम्य प्रयोक्ता स च मुनिरनुयातारुन्धती को वसिष्ठस्तव वितरतु भद्रं भूयसे मङ्गलाय तव वितरतु भद्रं भूयसे मङ्गलाय इति निष्क्रांताः सर्वे। इस तरह से हमारा तृतीय अंक का वाचन समाप्त हुआ। तब तक के लिए नमः संस्कृताय। फिर मैं अगली वीडियो के साथ आपके साथ मिलूँगा। तब तक के लिए नमः संस्कृताय मित्राणि।